व्रजेश्वरः शौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वां निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुठारकृत्तं त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौगुलवोऽथ वेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथा सुगन्धिं चित्रं पिशाच्यानः तत्कुमारः चित्रं पुरैवा कथिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत् दिने दिनेऽथ प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादयि वासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहासमितः कथा सङ्कुलिता कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्य पाणिं त्वयीश किं न कृतं वधूभिः भवद्वपुस्पर्शन कौतुकेन कराकरं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलं बतुलामलासीः निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कतमान्न भेजे सतादृशः पाहि हरे गदान्माम्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।